जावा मध्ये थिस् कीवर्ड इत्यस्य उपयोगविषये विद्यमाने पाठे भवद्भ्यः स्वागतम् अस्मिन् पाठे वयं थिस् कीवर्ड इतीदं कथम् उपयोक्तव्यमिति तथा थिस् कीवर्ड इतीदं फील्ड एभिः सह कथमुपयोक्तव्यम् इति अपि च थिस् कीवर्ड इदं कन्स्ट्रक्टर इत्येषां परिवर्तनाय कथमुपयोक्तव्यमिति च ज्ञास्यामः अत्र वयम् उबुन्तु वर्जन 1110 जेडीके 16 एक्लिप्स 370 इमानि उपयुञ्ज्महे पाठमिदम् अनुसर्तुं भवद्भिः जावा मध्ये एक्लिप्स इतीदमुपयुज्य कन्स्ट्रक्टर रचना ज्ञातव्या न चेत् तत्सम्बद्धपाठार्थम् अधो निर्दिष्टं जालपुटं पश्यन्तु http://www.spoken tutorial.org अधुना वयं थिस् कीवर्ड अस्य उपयोगः कथमिति ज्ञास्यामः कन्स्ट्रक्टर मध्ये थिस् इतीदं ऑब्जेक्ट इतीदं प्रति विवृणोति थिस् इतीदम् उपयुज्य कन्स्ट्रक्टर मध्ये वयं ऑब्जेक्ट इत्यस्य किञ्चन मेम्बर इतीदमपि रेफर कर्तुं शक्नुमः अधुना वयं थिस् कीवर्ड अस्य उपयोगं फील्ड इत्येतैः सह अवलोकयामः थिस् कीवर्ड इदं नाम्नि विद्यमानानां संशयपरिहारार्थं सहायकं वर्तते वयमत्र तादृशम् उदाहरणं पश्यामः तदर्थं एक्लिप्स पिदधातु स्टुडेन्ट् क्लास इति पूर्वतनपाठस्य रचनाम् उद्घाटयाम डिफॉल्ट् कन्स्ट्रक्टर इतीदं निष्क्रियं करोतु तथा कन्स्ट्रक्टर इदं पैरामीटर इत्येतेन सह निष्क्रियं करोतु प्रथमस्य ऑब्जेक्ट द्वयस्य कोड च निष्क्रियं भवेत् अधुना पैरामीटराइज्ड कन्स्ट्रक्टर इतीदम् अवलोकयतु the roll number तथा the name इमे कन्स्ट्रक्टर अस्मै प्रेशिते निरूपके स्तः roll number तथा name इमे इन्स्टेन्ट् वेरियेबल स्तः अधुना अहं roll number अपि च name आभ्याम् आर्ग्युमेण्ट् इमे परिवर्तयामि अतः वयं कन्स्ट्रक्टर मध्ये roll number समं roll number तथा name समं name इति प्राप्तवन्तः सञ्चिकां रक्षयतु तथा रन् करोतु तदर्थं Ctrl S नुदतु तथा Ctrl F11 च नुदतु एवं वयम् अधोनिर्दिष्टपरिणामान् प्राप्तवन्तः I am a parameterized constructor 0 null अधुना कोड प्रति आगच्छतु वयं कोड मध्ये प्रबोधनद्वयं दद्मः युष्माकं मौस प्रबोधनचिह्नस्य उपरि अस्ति The assignment to the variable roll number has no effect इति वयं द्रष्टुं शक्नुमः The assignment to the variable name has no effect इत्यपि च roll number तथा name इति कन्स्ट्रक्टर द्वयं लोकल वेरिएबल स्तः मेथड अथवा ब्लॉक मध्ये यत् वेरिएबल प्राप्तं भवति तत् लोकल वेरिएबल इति कथ्यते अत्र roll number तथा name इमे 11 तथा राजु इतीमे मौल्ये प्राप्नुतः 11 अपि च राजु इमे मौल्ये कन्स्ट्रक्टर प्रति प्रेशितवन्तः अतः एवम् परन्तु एकवारं ते कन्स्ट्रक्टर तः बहिरागच्छतः चेत् ते उपयोक्तुं वयं न शक्नुमः एवं roll number तथा name इतीमे इन्स्टेन्स् वेरियेबल् स्तः ते यदा ऑब्जेक्ट रचना समभवत् तदा एव 0 तथा null मौल्यार्थं इनिशियलाइज्ड स्तः अतः वयं 0 तथा null इति परिणामे प्राप्तवन्तः अधुना वयं कन्स्ट्रक्टर मध्ये सूक्ष्मपरिवर्तनानि कुर्मः तदर्थं थिस् डॉट roll number इक्वल टु roll number इति टङ्कयतु थिस् डॉट name इक्वल टु name इत्यपि च टङ्कयतु अधुना सञ्चिकां संरक्ष्य रन् करोतु तदर्थं Ctrl S नुदतु तथा Ctrl F11 च वयम् अधोनिर्दिष्टानि परिणामानि प्राप्तवन्तः I am a parameterized constructor 11 एवं राजु इति च
अस्य कारणं तु थिस् डोट् roll number एवं थिस् डोट् नमे इत्येते roll number एवं नमे इत्येते प्रति रेफर् भवति तथा अत्र roll number अपि च नमे इत्येते मेथड् मध्ये प्रेशिते आर्ग्युमेण्ट् स्तः लोकल् तथा इन्स्टेन्स् वेरियेबल् एतयोः मध्ये संशयनिवृत्तये वयं कीवर्ड् इदम् उपयुञ्ज्महे अधुना वयं कन्स्ट्रक्टर् इत्येतेषां परिवर्तनाय थिस् कीवर्ड् अस्य उपयोगः कथम् इत्यवलोकयामः वयं थिस् कीवर्ड् इदं कन्स्ट्रक्टर् एकस्य अन्तः अन्यस्यैकस्य आह्वानार्थम् उपयुञ्ज्महे परन्तु कन्स्ट्रक्टर् तु तस्मिन्नेव क्लास् मध्ये भवेत् इदं एक्स्प्लिसिट् कन्स्ट्रक्टर् इन्वोकेशन् इति उच्यते समीचीनम् अधुना वयं पूर्वे एव कृतं स्टुडेन्ट् इति क्लास् इतीदं प्रति गच्छामः तदर्थम् इदं सक्रियं करोतु आद्यस्य कन्स्ट्रक्टर् द्वयस्य इन्स्टेन्स् वेरियेबल् इमानि तेषां मौल्यनिर्धारणार्थम् अधुना निष्क्रियं करोतु अनन्तरं द्वितीयं तृतीयम् ओब्जेक्ट् इमे यो भागः रचयति तद्भागमपि निष्क्रियं करोतु अधुना पेरामीटर् रहितं कन्स्ट्रक्टर् इतीदं प्रति आगच्छतु कर्ली ब्रेकेट् इत्यस्यानन्तरं ब्रेकेट् मध्ये 11 तथा सेमिकोलन् च लिखतु द्वितीये कन्स्ट्रक्टर् मध्ये थिस् ब्रेकेट् मध्ये 11 कोमा डबल कोट्स् इत्यस्यान्तः रजु सेमिकोलन् इति टङ्कयतु अधुना सञ्चिकां रक्षयित्वा रन् करोतु तदर्थं Ctrl X अपि च Ctrl F11 इमे नुदतु वयम् अधोनिर्दिष्टान् परिणामान् प्राप्तवन्तः I am a parameterized constructor I am a constructor with a single parameter I am default constructor 11 अपि च रजु अधुना अहं फलितं विवृणोमि यदा ओब्जेक्ट् रचना सम्भवति तदा एव तत्सम्बद्ध कन्स्ट्रक्टर् अस्य आह्वानं सम्भवति अत्रत्यं कन्स्ट्रक्टर् यदस्ति तत् आर्ग्युमेण्ट् रहितमस्ति अत्र नियामकं कन्स्ट्रक्टर् अस्य प्रथमपङ्क्तौ आगच्छति तत्तु थिस् ब्रेकेट् मध्ये 11 इति निरूपकं प्रापयति अतः सिंगल इंटिजर आर्गुमेन्ट् इतीदं स्वीकुर्वाणं कन्स्ट्रक्टर् यदस्ति तत् आह्वयति तदनन्तरं नियन्त्रकं ब्रेकेट् मध्यस्थं 11 कोमा रजु इत्यत्र आगच्छति अतः इदं इंटिजर आर्गुमेन्ट् एकं तथा स्ट्रिंग आर्गुमेन्ट् एकं स्वीक्रियमाणं कन्स्ट्रक्टर् इदम् आह्वयति अतः कन्स्ट्रक्टर् इदं एक्सिक्यूट् भूत्वा I am parameterized constructor इति फलितं अस्माभिः प्राप्तम् अधुना इन्स्टेन्स् वेरियेबल् इमे 11 तथा रजु इतीमे प्रति इनिशियल् भवति यतः वयं तम् अग्रे प्रेशितवन्तः अधुना नियामकं कालिंग कन्स्ट्रक्टर् इतीदं प्रति आगच्छति अतः द्वितीयं कन्स्ट्रक्टर् एक्सिक्यूट् सम्भवति वयम् अतः I am constructor with single parameter इति फलितं प्राप्तवन्तः तदनन्तरं नियन्त्रकं प्रथमं कन्स्ट्रक्टर् इतीदं प्रति गत्वा तम् एक्सिक्यूट् करोति वयमतः I am a default constructor इति फलितं प्राप्नुमः अग्रे studentDetail इति मेथड् एक्सिक्यूट् भवति अतः 11 अपि च रजु इति फलिते प्राप्तमस्माभिः वयमधुना लघुपरिवर्तनमेकं कुर्मः थिस् इतीदं निरूपकं कन्स्ट्रक्टर् अन्ते स्थापयामः
कम्पैलर अस्माकं दोषं दर्शयति मौस् तु अधुना दोषवाक्यस्य उपरि अस्ति वयम् एवं प्राप्नुमः कन्स्ट्रक्टर मध्ये प्रथमं निरूपकं कन्स्ट्रक्टर काल् एव भवेत् अतः वयमिदं कन्स्ट्रक्टर अस्य प्रथमं पङ्क्तिं कुर्मः इदं कन्स्ट्रक्टर अस्य प्रथमं पङ्क्तिं करोतु अधुना दोषः नास्तीति वयम् अवगतवन्तः एवं पाठेऽस्मिन् वयम् थिस् कीवर्ड अस्य फील्ड इत्येतैः सह उपयोगः थिस् कीवर्ड इत्यस्य कन्स्ट्रक्टर परिवर्तनार्थम् उपयोगः एकस्मिन् कन्स्ट्रक्टर मध्ये थिस् कीवर्ड उपयोगः कथं सम्भवतीति च ज्ञातवन्तः स्वावलोकनार्थं पूर्वे कृते एम्प्लॉयी क्लास् मध्ये पेरामीटर् द्वयात्मकं कन्स्ट्रक्टर एकं रचयन्तु थिस् कीवर्ड इतीदं इन्स्टेन्स् वेरियेबल् इतीमानि इनिशियल् कर्तुम् उपयोजयतु एवं पेरामीटर् रहितं पेरामीटर् सहितमेकं च कन्स्ट्रक्टर एकं रचयतु पाठोक्तवत् कन्स्ट्रक्टर परिवर्तनार्थं थिस् कीवर्ड इदम् उपयोक्तुम् अवगच्छतु स्पोकन ट्युटोरियल प्रति अधिकविवरणार्थम् अधोनिर्दिष्टं जालपुटं पश्यन्तु http://spoken-tutorial.org/what is a spoken tutorial इदं स्पोकन ट्युटोरियल परियोजनां विवृणोति यदि भवतां समीपे उत्तमं बैण्डविड्थ नास्ति तर्हि एतत् अवचित्य पश्यतु स्पोकन ट्युटोरियल टीम पाठमिदमुपयुज्य कार्यशालां चालयति ये ऑनलाइन परीक्षायाम् उत्तीर्णतां यान्ति तेभ्यः प्रमाणपत्रमपि ददाति अधिकविवरणार्थं contact@spoken-tutorial.org इति अणुसङ्केते सम्पृच्यताम् स्पोकन ट्युटोरियल प्रोजेक्ट तु तल्क् तो a टीचर इति परियोजनायाः भागः अस्ति इमं प्रकल्पं राष्ट्रिय साक्षरता मिशन इति संस्था आईसीटी म्हृद् भारतसर्वकार इत्यस्य माध्यमेन समर्थितवती अस्ति अधिकविवरणार्थं http://spoken-tutorial.org/nmeict-intro इत्यत्र पश्यन्तु वयं पाठस्यान्तं प्राप्तवन्तः अनुवादकः प्रवाचकश्च विद्वान् नवीन् भट्टः उप्पिनपत्तनं धन्यवादः